मीट द गिम्पिति पाठेस्मिन् सर्वेभ्यः स्वागतम्। राल्फ स्टेनार्ट् महाभागः इदं ब्रह्मन् इति नार्दर्न् जर्मनी देशे ध्वन्यङ्कनं कृतवान् अस्ति। अत्र फोर्ग्राउण्ड् अपि च बैकग्राउण्ड् कलर् इति संवादपेटिका विद्यते। षट् विभिन्नविधानेषु भवान् वर्णान् चेतुं शक्नोति। प्रथमविधाने एच् एस् वि आर् जि बि इत्येताः अवसर्पिण्यः भवान् द्रष्टुं शक्नोति, अपि च ताः क्रमशः ह्यू, सेचुरेशन्, वेल्यू, रेड्, ग्रीन्, ब्लू इत्येवम् अवतिष्ठन्ति। अत्र अहं फोर्ग्राउण्ड् कलर् रूपेण कृष्णं चिनोमि, अपि च ह्यू, सेचुरेशन्, वेल्यू, रेड्, ग्रीन्, ब्लू इत्येतेषां सर्वेषां मूल्यं शून्यम् अस्ति इति द्रष्टुं शक्यते। अपि च ह्यू इत्यस्य मूल्यं यदा अहं वर्धयामि तदा किमपि न परिवर्त्यते। कृष्णः कृष्णे एव अवशिष्यते यतोहि मूल्यं शून्यम् अस्ति। अपि च यदा अहं मूल्यं वर्धयामि तदा धूसरस्य विभिन्नछायाः प्राप्नोमि। यदा मूल्यं शून्यं भवति तदा अहं सेचुरेशन् इतीदं वर्धयितुं शक्नोमि, अपि च किमपि न परिवर्त्यते। किन्तु यदा अहं सेचुरेशन् इतीदं वर्धयामि तदा अन्यासु अवसर्पिणीषु वर्णः किञ्चित् परिवर्त्यते इति भवान् द्रष्टुं शक्नोति। यदि अहं ह्यू इतीदं कर्षयामि तर्हि किमपि न भवति, किन्तु यदा अहं सेचुरेशन् इतीदं कर्षयामि तदा वेल्यू इत्यस्य वर्णः नीलवर्णरूपेण परिवर्तते। यदि भवान् एच् एस् वि इति व्यवस्थया वर्णं चेतुम् इच्छति तर्हि सेचुरेशन् अपि च वेल्यू इत्येतयोः अवसर्पिणीम् उपरि कर्षयतु, अपि च ह्यू इति अवसर्पिण्याम् इन्द्रधनुषः भिन्नवर्णाः प्राप्यन्ते, भवान् एभ्यः वर्णेभ्यः चेतुं शक्नोति। अत्र रेड्, ग्रीन् अपि च ब्लू इति अवसर्पिणीषु एच् एस् वि अवसर्पिणीनाम् अनुसारेण वर्णाः परिवर्त्यन्ते इति भवान् द्रष्टुं शक्नोति, अपि च अनेन वर्णचयनं सुलभं भवति। यदि भवान् पेलववर्णम् इच्छति तर्हि सेचुरेशन् इति अवसर्पिणीं व्यवस्थापयतु, यदि गाढतरवर्णानां सम्यक् मिश्रणम् इच्छति तर्हि तदनुसारं वेल्यू इति अवसर्पिणीम् अवनयतु, अपि च रेड्, ग्रीन् अथवा ब्लू इति अवसर्पिणीषु मात्रां चिनोतु। अतः ह्यू सेचुरेशन् अपि च वेल्यू इतीदम् अवगन्तुं सुलभं नास्ति, किन्तु वर्णान् चेतुम् अयम् उत्तमः मार्गः। यदा अहं निर्दिष्टवर्णं व्यवस्थापयितुम् इच्छामि तदा एव अहम् इमां संवादपेटिकाम् उपयुञ्जे। उदाहरणार्थं यदि अहं मध्यमधूसरवर्णम् एव इच्छामि तर्हि अहं वेल्यू इति अवसर्पिणीं 50% अवनयामि, अतः 0% अपि च 100% इति अनयोः मध्ये मूल्यं विभाजितं भवति। आर् जि बि अवसर्पिणीषु अहं 127 इति संख्यां प्रति निश्चिनोमि, अपि च भवान् मध्यमधूसरवर्णम् एव प्राप्नोति। इदानीं वयम् अन्यसंवादपेटिकाणामुपरि दृष्टिं नयामः। इयं संवादपेटिका एच् एस् वि इति वर्णप्रतिकृतिम् आधारितम् अस्ति, अपि च प्रथमं भवान् यं वर्णं प्राप्तुम् इच्छति तं वर्तुले चिनोतु। अपि च अनन्तरं त्रिकोणे वेल्यू सेचुरेशन् इतीदं चिनोतु। अतः ह्यू इत्यस्य चयने कृते अत्र त्रिकोणे समान ह्यू इत्येतस्य वेल्यू अपि च सेचुरेशन् इत्येतयोः कृते भिन्नमूल्यानि प्राप्यन्ते।
अग्रिमसंवादपेटिका अनेन सह अत्र साम्यं भजते। संवादपेटिकायाम् अस्याम् ह्यू इतीदं चेतुं प्रच्छेदः अस्ति, अपि च अस्मिन् चतुष्कोणस्थे त्रिकोणे विद्यमानवर्णसदृशः एव अप्राप्यते। अपि च इदानीं भवान् अस्मात् स्थानात् भवतः वर्णं चेतुं शक्नोति अथवा अत्र ह्यू इतीदं परिवर्तयितुं शक्नोति, अपि च भवतः नूतनवर्णं चिनोतु। अत्र भवान् सेचुरेशन् इतीदं प्रति विपरिवर्तनं कर्तुमपि शक्नोति, अपि च वेल्यू अपि च ह्यू इत्यनयोः अवसर्पिण्याः अवनयनात् प्राप्तं संयोजनं चिनोतु। भवान् गाढतरवर्णं प्राप्तुम् अत्र वेल्यू इतीदं निश्चिनोतु, अपि च तदनुसारेण सेचुरेशन् अपि च ह्यू इतीदं परिवर्तयतु। अनेन प्रकारेण इदं रेड, ग्रीन एंड ब्लू इत्येतेषां कृते साहाय्यं करोति। मम इच्छानुसारम् अहं वर्णेषु नीलवर्णस्य मूल्यं परिवर्तयितुं शक्नोमि, अनन्तरं तेनैव क्रमेण रक्तहरितवर्णयोः अपि मूल्यं परिवर्तयितुं शक्यते। इयं संवादपेटिका पूर्वतनापेक्षया न नावीन्ययुक्ता। वाटर कलर मिक्सअप इतीदम् अग्रिमा संवादपेटिका अस्ति। इयम् अवसर्पिणी अत्र वर्णानां कुण्डिकासु टिप्पिङ्ग् इत्यस्य तीव्रतां व्यवस्थापयति, अपि च भवान् अस्याः पेटिकायाः वर्णं चेतुं शक्नोति। अपि च अयम् अत्र फलितवर्णः अस्ति, भवान् वर्णमेकं चेतुं शक्नोति। पीतवर्णः चितः अस्ति इति चिन्तयामः। इमं वर्णं प्रति अहं किञ्चित् नीलवर्णं किञ्चित् रक्तवर्णञ्च योजयामि, अनेन फलितेन पङ्कसदृशवर्णः प्राप्यते। अस्याः संवादपेटिकायाः अहम् असकृत् उपयोगं न करोमि। इयं संवादपेटिका सक्रियं पैलेट् इतीदं दर्शयति, अपि च भवान् अन्यत्र क्वचित् पैलेट् इतीदं व्यवस्थापयितुं शक्नोति। इदं केवलं चित्रणपरिकल्पनायाः अपि च जालपुटपरिकल्पनायाः कृते उपयोगकरम् अस्ति। अहम् इमां संवादपेटिकाम् उपयुज्य अधिकं कदापि किमपि न कृतवान्। अत्र प्रिंटर् कलर् इत्येतस्य विवरणम् इतोपि अवशिष्टम् अस्ति। इयं संवादपेटिका केवलं वृत्तिमतानां मुद्रकाणां कृते इति मे मतिः। रेड, ग्रीन अपि च ब्लू इत्येतस्य अपेक्षया मुद्रकेषु सियान, मेजेण्टा अपि च येल्लो इत्येतेषाम् उपयोगः क्रियते, यतोहि इमानि वर्णान् वियोगं कुर्वन्ति। रेड, ग्रीन अपि च ब्लू इत्येतेषां मिश्रणेन श्वेतवर्णः उत्पद्यते। यदि अहं सियान, मेजेण्टा अपि च येल्लो इत्येतान् शून्यं प्रति मुद्रके व्यवस्थापयामि तर्हि नूनं श्वेतपत्रं मुद्रितं भवति। यदि कृष्णं मुद्रितुम् इच्छामि तर्हि सियान, मेजेण्टा एण्ड् येल्लो इतीदं 100 प्रति व्यवस्थापयितुं शक्नोमि, अपि च मह्यं सम्पूर्णं कृष्णपत्रं प्राप्यते। इमे वर्णाः इमे रङ्गाः च प्रकाशात् वियोगं प्राप्नुवन्ति, अपि च केवलं सियानितीदं प्रतिफलितं भवति, अपि च तेषां मिश्रणेन भवान् अधिकाधिकं प्रकाशात् वियोगं कर्तुं शक्नोति, मुद्रितुम् इष्टान् सर्वान् वर्णान् प्राप्तुं शक्नोति। दृग्गोचराः केचन वर्णाः मुद्रितुम् अशक्याः, अतः फलितं परिवर्त्यते।
चतुर्थी अवसर्पिणी के इतीदं कृष्णवर्णस्य प्रातिनिध्यम् आवहति। नीलवर्णेन सह असहमानतां वारयितुं कृष्णवर्णस्य कृते के इति व्यवस्थापितम् अस्ति। यदा मम पृष्ठभूमिवर्णं श्वेतवर्णम् अहं नुदामि तदा किमपि न परिवर्त्यते इति भवान् द्रष्टुं शक्नोति। वर्णाः समानाः एव सन्ति, किन्तु सियानितीयम् अवसर्पिणी अधः आगता, अपि च के इतीदम् अवसर्पिणी उपरि गता। वयं तस्य पुनरावर्तनं कुर्मः। वाय् इति अवसर्पिणीं 40 प्रति, एम् इतीदम् 80 प्रति, अपि च सि इतीदं 20 प्रति अवनयन्तु। इदानीं यदा अहं वर्णं चिनोमि तदा भवान् एम् इति अवसर्पिणीं 75, वाय् इत्यत्र 26, अपि च के इत्यत्र 20 इति संख्याः प्राप्नोति। अतः वर्णः न परिवर्तितः इति भवान् द्रष्टुं शक्नोति, किन्तु चित्रे एतावता एव सियान्, मेजेण्टा, पीतवर्णः इत्येतेषां मिश्रणम्। इदानीं मेजेण्टा, पीतवर्णः, कृष्णवर्णः इत्येतेषां मिश्रणरूपेण परिवर्त्यते। कृष्णमसि किञ्चित् न्यूनमूल्येन लभ्यते, अतः अत्र स्थिरबिन्दुं प्रति मैकी सियान् इत्यस्य मिश्रणं मेजेण्टा अपि च पीतवर्णस्य अपेक्षया मेजेण्टा, पीतवर्णः, कृष्णवर्णः च इत्येतेषां मिश्रणम् उपयुक्तम् अस्ति। अतः इदानीं वयं वर्णचयनम् इत्यस्य 6 संवादपेटिकाः समापितवन्तः, किन्तु कलर् स्वाप्स् इति इमे द्वे अवशिष्टे। पूर्ववर्तिवर्णः मम फोर्ग्रौण्ड् इति वर्णः, अपि च अन्यः बैक्ग्रौण्ड् इति वर्णः अस्ति। यदा तस्य उपरि अहं नुदामि तदा भवान् अत्र व्यवस्थापयितुं शक्नोति। यदि भवान् इमान् वर्णान् चित्रे अथवा चयने इच्छति तर्हि तत्स्थानस्य उपरि इमान् वर्णान् कर्षयतु, अपि च इदं तेन वर्णेन पूरितं भवति। भवान् कलर् स्वाप्स् इति इदं साधनपेटिकायां प्राप्तुं शक्नोति। नूनं फैल् प्रिफरेन्सेस् इत्यत्र गत्वा अनन्तरं टूल् बाक्स् इत्यत्र गच्छतु, अपि च अत्र भवान् फोर्ग्रौण्ड्, बैक्ग्रौण्ड् कलर्, ब्रश्, एक्टिव् इमेज् इतीदं पश्यति। अहमिदम् अनन्तरं पिदधामि, यतोहि मम साधनपेटिकायाम् इदं बहु स्थानं गृह्णाति। फोर्ग्रौण्ड् अपि च बैक्ग्रौण्ड् कलर् इत्यस्य विनिमयं कर्तुं कलर् स्वाप्स् इतीदं दक्षिणभागे कोणे उपरि लघुचित्रकम् अस्ति। एक्स् इति कीलकनोदनेन अपि इदं कर्तुं शक्यते। अतः वामभागे कोणे विद्यमानं चित्रकं पुरोदेशे पृष्ठदेशवर्णान् कृष्णश्वेतवर्णौ प्रति व्यवस्थापयितुम् उपयुज्यते। इदम् उत्तमं लक्षणमस्ति। कलर् पिकर् इतीदं भवतः इच्छानुसारं पटलात् यं कञ्चित् वर्णम् अथवा जालपुटात् अपि चेतुम् अस्ति। अपि चान्ते हेक्स् कोड् इतीदं वर्णान् निरूपयितुं क्षेत्रमेकम् अस्ति इति भवान् द्रष्टुं शक्नोति। अपि च यदा अहं वर्णं परिवर्तयामि तदा भवान् कोड् कथं परिवर्त्यते इति भवान् द्रष्टुं शक्नोति, अपि च अहं हेक्स् कोड् इत्यत्र टङ्कयितुमपि शक्नोमि, अपि च वर्णं प्राप्तुम् अथवा वर्णयुक्तं नामानि भवान् लिखितुं शक्नोति। उदाहरणार्थम् अहं एल् इति टङ्कयामि, अपि च भवान् सर्ववर्णान् लान् हरिते प्राप्नोति। इदञ्च लान् हरितमस्ति। अतः इदम् आसीत् सविस्तृतः वर्णसंवादः। अहं मार्गविषयकं बहु भाषितवान् इति चिन्तये। स्पोकन् ट्युटोरियल् प्रकल्पाय अनुवादकः वासुदेवः, प्रवाचकश्च श्रीनवीनभट्टः उप्पिनपट्टणम्। धन्यवादाः।